नमस्सर्वेभ्यः। अद्य समासवर्गस्य पञ्चमः पाठः। अद्य वयं चतुर्थी तत्पुरुषस्य तथा पञ्चमी तत्पुरुषस्य नियमान् उदाहरणानि च पठामः। गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। सामान्य तत्पुरुष समासस्य अध्ययनं कुर्वन्तः स्मः। तत्र सप्त प्रभेदाः सन्ति। प्रथमा, द्वितीया, तृतीया, चतुर्थी, पञ्चमी, षष्ठी, सप्तमी इति। तत्र प्रथमा, द्वितीया, तृतीया एतेषां समासानां सामान्यनियमाः अस्माभिः ज्ञाताः। प्रथमा तत्पुरुषे पूर्व, अपर, अधर, उत्तर, अर्ध एते शब्दाः षष्ठ्यन्तेन सुबन्तेन सह समासं प्राप्नुवन्ति। पूर्वं कायस्य पूर्वकायः, अर्धं पिप्पल्याः अर्धपिप्पली इत्यादीनि उदाहरणानि दृष्टानि। द्वितीया तत्पुरुषे द्वितीयान्तं सुबन्तं श्रित, अतीत, पतित, गत, अत्यस्त, प्राप्त, आपन्न एतैः शब्दैः सह समासं प्राप्नोति। कृष्णं श्रितः, कृष्णश्रितः इत्यादीनि उदाहरणानि भवन्ति। तृतीया तत्पुरुषे बहवः नियमाः गतवर्गे दृष्टाः। तृतीयान्तः हेतुवाचकः शब्दः। हेतुः इत्युक्ते कारणं भवति। कारणवाचकः शब्दः, तस्य सुबन्तेन सह समासः भवति। विद्यया मान्यः, विद्यामान्यः। तत्र विद्या मान्यत्वे हेतुः कारणं भवति, तस्य गौरवस्य कारणं भवति विद्या। एवं यत्र क्तप्रत्ययान्तः शब्दः भवति तेन सह कर्तृवाचकम् अथवा करणवाचकं तृतीयान्तं समस्यते। रामेण हतः, हतः इति क्तप्रत्ययान्तः शब्दः हननस्य कर्ता भवति रामः। रामेण हतः रामः हतः। एवमेव बाणेन हतः, बाणः करणं, बाणेन हतः बाणहतः इत्यपि समासः भवति। अन्यः नियमः अस्ति यत्र तृतीयान्तः शब्दः सदृश, ऊन, मिश्र इत्यादिभिः शब्दैः सह समासं प्राप्नोति। मात्रा सदृशी, मातृसदृशी, एकेन ऊनः एकोनः, गुडेन मिश्रः गुडमिश्रः इत्यादि उदाहरणानि भवन्ति। पुनश्च यत्र खाद्यपदार्थः अस्ति तेन सह यस्य मिश्रणं क्रियते व्यञ्जनस्य अथवा अन्यपदार्थस्य, तत्र तृतीया तत्पुरुषसमासः भवति। क्षीरेण अन्नं क्षीरान्नं, दध्ना ओदनः दध्योदनः इत्यादि। अग्रे चतुर्थी तत्पुरुषः। तत्र मध्ये कैश्चित् विसर्गसन्धेः विषये केचन प्रश्नाः पृष्टाः। समयः अस्ति चेत् वर्गानन्तरं वक्ष्यामि, यतोहि साक्षात् इदानीं तत्र प्रवेशः क्लेशाय। विसर्गसन्धिः कथं भवति इति भिन्नः विषयः। समयम् अनुसृत्य अद्य वर्गस्य अन्ते वा अथवा अग्रिमवर्गस्य अन्ते वा विसर्गसन्धेः विषये किञ्चित् वक्ष्यामि। इदानीम् अग्रे चतुर्थी तत्पुरुषं पश्यामः। चतुर्थी तत्पुरुषे नियमद्वयम् अस्माभिः अधीयते। आदौ चतुर्थ्यन्तस्य पदस्य बलि, हित, सुख, रक्षित एतैः शब्दैः सह समासः भवति। बलिः यत् ऑफरिंग इत्युच्यते, सः बलिः। बलिः इत्युक्ते किं सैक्रिफाइस इत्यर्थः न। सामान्यतः सः अर्थः प्रतीयेत, विशिष्य प्रादेशिकभाषासु। से कटिंग ऑफ द हेड ऑफ से एन एनिमल और ए पर्सन इत्यर्थः न,
सामान्यतः वयं यद् दद्मः, यथा बहुषु गृहेषु यदा अन्नं क्रियते, अन्नस्य कश्चित् भागः काकेभ्यः इति दीयते, सः बलिः। सो भोजनं दीयते इत्यर्थः, प्राणिभ्यः वा पशुभ्यः वा पितृभ्यः वा, सः बलिः। हितं यत्तु हितकरं भवति, सुखं रक्षितम् अर्थः ज्ञायते। चतुर्थ्यन्तस्य तैः सह समासः भवति। भूतेभ्यः बलिः भूतबलिः। अत्रापि भूतशब्दस्य अर्थः जीवाः इत्यर्थः, प्राणिनः, जीविभ्यः बलिः, अथवा पंचभूतानि इत्यत्र भूतेभ्यः बलिः। भूत इत्यस्य अन्यः अर्थः विशिष्य कन्नड भाषायां तु अस्ति, प्रेताः इत्यर्थः, सः अर्थः न। भूतेभ्यः बलिः, अन्येभ्यः जीविभ्यः यद्दीयते भोजनं सः इत्यर्थः। भूतेभ्यः इति अत्र चतुर्थी विभक्तौ भवति। सर्वेभ्यः हितं सर्वहितं। स्वजनेभ्यः सुखं स्वजनसुखं। शिशवे रक्षितं शिशुरक्षितं। So something which is being saved for the child. मात्रा सामान्यतः क्रियते, यदि सम्यक् किमपि पाकः क्रियते, शिशुः गृहे नास्ति, आगच्छति, तर्हि तदर्थं रक्ष्यते। अतः शिशवे रक्षितं शिशुरक्षितं, गवे रक्षितं गोरक्षितम् इत्यादि। सेव्ड फॉर somebody इत्यर्थः अत्र। एवं सुखं for somebody, hitam beneficial for somebody, bali offering for somebody। सर्वत्र चतुर्थ्यर्थः अस्ति। चतुर्थी विभक्तेः एतैः सह समासः भवति इति प्रथमः नियमः। बलि हित सुख रक्षित एतानि पदानि उत्तरपदानि भवन्ति। द्वितीयः नियमः अस्ति चतुर्थ्यन्तस्य अर्थशब्देन सह समासः भवति। अस्य उपयोगः बहुधा क्रियते अस्माभिः। अर्थशब्देन सह चतुर्थ्यन्तस्य समासः। पुत्राय अयम्, पुत्रस्य कृते यदस्ति सः पुत्रार्थः। अत्र पुत्रशब्दस्य अर्थशब्देन सह समासः। कः पुत्रार्थः? अश्वः स्यात्। कश्चित् अश्वः पुत्रार्थं क्रीतः। पुत्राय अयं पुत्रार्थः अश्वः। छात्राय इदं, छात्रार्थं पुस्तकम्। संभाषणाय इयं, संभाषणार्था भाषा। So a horse for the son, a book for the student, language for speaking. So putrarthah, छात्रार्थं, संभाषणार्था। अनेनैव ज्ञातं स्यात् नियमः। अत्र अर्थशब्दः उत्तरपदं भवति। त्रिषु लिङ्गेषु अपि प्रयोगः भवति। बालेभ्यः इमानि बालार्थानि फलानि। तत्र अयं नियमः अर्थशब्देन यदा चतुर्थी तत्पुरुषः क्रियते तदा विशेष्यम् आश्रित्य लिंग विभक्ति वचनानि भवन्ति। अस्माभिः पूर्वं सामान्य नियमः अधीतः। कः? तत्पुरुष समासे उत्तरपदस्य लिंगं यदस्ति तदेव भवति इति। अत्र उत्तरपदस्य विशिष्टं लिंगं नास्ति। अर्थ शब्दः अस्ति, किन्तु समस्तपदस्य लिंगं विशेष्यम् आश्रित्य भवति। अतः एव मया तत्र कंसेषु विशेष्यम् अपि दत्तम्। यदि अश्वः अस्ति तर्हि पुत्रार्थः अश्वः। यदि पुत्राय पुस्तकं क्रियते तर्हि पुत्रार्थं पुस्तकम्। यदि पुत्राय फलानि भवन्ति तर्हि पुत्रार्थानि फलानि। विशेष्यम् आश्रित्य लिंगं विभक्तिः वचनं च भवति अर्थशब्देन समासे। देवाय अयं देवार्थः धूपः। तदेव अत्र अयम् इत्यनेन उच्यते। अत्र अर्थशब्दः विग्रहवाक्ये न उच्यते।
किं लिङ्गम् इति बोधयितुं सर्वनामपदस्य उपयोगः क्रियते। देवाय अयं देवार्थः। कः देवार्थः? धूपः, दीपः किमपि भवति, पुल्लिङ्गे कश्चित् शब्दः। देवाय इयं यदि स्त्रीलिङ्गे अस्ति तर्हि देवार्था पूजा। यदि नपुंसकलिङ्गे अस्ति देवाय इदं देवार्थं नैवेद्यम्। अत्र वस्तुतः देवाय इत्येव अर्थः। देवार्थ इत्यस्य देवाय इत्येव अर्थः। लिङ्गं बोधयितुम् अयम् इदम् इदम् अयम् इयम् इदम् इति सर्वनामपदस्य उपयोगः क्रियते। देवाय एषः देवार्थः इत्यपि वक्तुं शक्यते। इदं शब्दस्य प्रयोगः सामान्यतः क्रियते। अन्य सर्वनामपदमपि उपयोक्तुं शक्यते। तस्य प्रयोजनं तु लिङ्गनिर्णयः एव। The actual vigraha is only for deva. Devaya ityeva vigrahah. यदि पुल्लिङ्गे किमपि अस्ति तर्हि देवार्थः, स्त्रीलिङ्गे अस्ति चेत् देवार्था, नपुंसकलिङ्गे अस्ति चेत् देवार्थम् इति भवति। एवमेव समस्तपदम् अत्र अस्तु। अयं नियमः अवगतम्। अर्थशब्देन सह यदा चतुर्थी विभक्तेः समासः क्रियते तदा लिङ्गं विशेष्यम् आश्रित्य भवति। लिङ्गं न ज्ञायते चेत् नपुंसकलिङ्गे भवति सामान्यतः। अग्रे पुनः अभ्यासं कुर्मः। अस्मिन् विषये इतोपि किञ्चित् वक्तव्यमस्ति, अनन्तरं वदामि। इदानीं समस्तपदं वक्तव्यम्। अत्र हितम् इत्यस्ति। राष्ट्राय हितं किं भवति इति समस्तपदं वक्तव्यम्। शोभा भगिनी। राष्ट्राय हितं राष्ट्रहितं। सम्यक्। राष्ट्राय हितं राष्ट्रहितम्। अग्रे महिलाभ्यः हितं। भवती एव वदतु भगिनि। महिलाभ्यः हितं महिलाहितं। महिलाहितं। कुलाय हितं। कुलाय हितं कुलहितं। कुलहितं। सर्वेभ्यः हितं। सर्वेभ्यः हितं सर्वहितं। सुहृद्भ्यः हितं। सुहृद्धितं। सुहृद्धितं। तत्र परसवर्णसन्धिः भवति। सुहृद् हितं सुहृद्धितम् इति सन्धिः भवति। आत्मने हितं। आत्मने हितं आत्माहितं। प्रातिपदिकं किम्? आत्महितं आत्महितं। सम्यक्। आत्मन् हित तत्र नकारस्य लोपे आत्महितम्। आत्मने हितम् आत्महितम्। रोगिणे हितं। रोगी प्रातिपदिकं रोगिन् रोगिहितं। प्रातिपदिकं। रोगिहितं। रोगिहितं। रोगिन् इति प्रातिपदिकं नकारस्य लोपे रोगिहितं। भिषजे हितं। बिषक्हितं। सन्धिः क्रियते चेत् बिषग्हितं। भिषग्हितं। सम्यक्। भिषग् हितं हकारस्य घकारः भवति, पुनः परसवर्णसन्धिः। भिषग्हितं। राष्ट्रहितं महिलाहितं कुलहितं सर्वहितं सुहृद्हितं आत्महितं रोगिहितं भिषग्हितं। सुहृद्हितं भिषग्हितं इत्यत्र परसवर्णसन्धिः अस्ति। अग्रिमं समस्तपदम् उपयुज्य वाक्यस्य रचना कर्तव्या। अश्वाय अयम् इत्यस्ति। तत्र अश्वाय अयम् इत्यस्य स्थाने समस्तपदं वक्तव्यम्। उमादेवी भगिनी।
You have to unmute yourself. अश्वाय अयं घासः अश्वघासः न न अत्रैव समासः घासः भिन्नः अश्वाय अयं किं भवति अर्थशब्देन समासः अश्वाय अयम् अश्वाय I am not able to sorry अश्व अर्थ अश्वार्थ अश्वार्थः घासः सम्यक् अश्वार्थः घासः अश्वार्थः घासः अश्वाय अयम् अश्वार्थः घासः सम्यक् उषा भगिनी विद्वद्भ्यः इयं दक्षिणा विद्वद्भ्यः इयं विद्वदर्था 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 दक्षिणा स्त्रीलिंगे दक्षिणा इति स्त्रीलिंगे अस्ति अतः विद्वदर्था दक्षिणा उत्तमं श्रीमती भगिनी भगवते इमानि कर्माणि भगवतानि इमानि भगवदर्थानि कर्माणि भगवते इमानि भगवदर्थानि नपुंसकलिंगे बहुवचनम् संस्कृताय इयं सेवा रोहन संस्कृताय इयं संस्कृत प्रातिपदिकं संस्कृतार्था सेवा सम्यक् संस्कृतार्था सेवा संस्कृताय इयं संस्कृतार्था वृष्ट्यै अयं जपः राधा भगिनी वृष्ट्यै अयं वृष्ट्यार्थं कः किं लिङ्गं भवति वृष्ट्यार्थः वृष्ट्यर्थः जपः वृष्टि अर्थ यण्सन्धौ वृष्ट्यर्थः जपः राष्ट्रहिताय इयं पद्मनाभन महोदय राष्ट्रहिताय इयं प्रार्थना राष्ट्रहितार्था प्रार्थना सम्यक् राष्ट्रहितार्था प्रार्थना उत्तमं तत्र राष्ट्रहितम् इत्यत्र राष्ट्राय हितं राष्ट्रहितं राष्ट्रहिताय इयं राष्ट्रहितार्था द्विवारं चतुर्थी तत्पुरुषः अस्ति राष्ट्रहितार्था प्रार्थना एवं यत्र अर्थशब्दः चतुर्थी तत्पुरुषे भवति तत्र विशेष्यस्य लिङ्गं वचनम् आश्रित्य समस्तपदं भवति पूर्वपदस्य वचनेन किमपि भेदः कोऽपि न भवति यथा विद्वद्भ्यः इयं वा विदुषे इयं वा विद्वदर्था समस्तपदे भेदः न भवति भगवते अथवा अन्यत्र कुत्रापि अश्वाय अयम् अश्वेभ्यः अयं सर्वदापि अश्वार्थः इत्येव वचनं विशेष्यस्य वचनम् आश्रित्य भवति न तु पूर्वपदस्य वचनं पूर्वपदस्य किं वा वचनं भवतु तत्र भेदः समस्तपदे भेदः न भवति इति एकः अंशः द्वितीयम् अस्य अर्थशब्देन सह चतुर्थी तत्पुरुषस्य उपयोगः अस्माभिः क्रियाविशेषणत्वेन अपि अधिकतया क्रियते अत्र किमस्ति द्रव्यस्य विशेषणम् अश्वार्थः घासः विद्वदर्था दक्षिणा भगवदर्थानि कर्माणि इत्यादि नामपदं विशेष्यम् अस्ति कदाचित् तु क्रियापदं विशेष्यं भवति तदा किं भवति यथा अहं पुत्रार्थं पचामि
पुत्राय पचामि, पुत्राय इत्यर्थः. So I cook for the son, for my son. So पुत्रार्थं पचामि. भोजनार्थं आगच्छ, भोजनाय आगच्छ इत्यर्थः. चतुर्थ्यर्थे अर्थशब्देन समासः. भोजनार्थं आगच्छ. सः दानार्थं बहूनि वस्तूनि आनीतवान्. दानार्थं आनीतवान् सर्वत्र क्रियायाः विशेषणं. पचामि पुत्रार्थं पचामि, आगच्छ भोजनार्थं आगच्छ, दानार्थं आनीतवान्, क्रयणार्थं स्थापितानि वस्तूनि पश्य. अत्र सर्वत्र क्रियाविशेषणम् अस्ति. तदा किं लिङ्गं भवति इति संशयः. यतोहि नामपदं चेत् तत्र यत् लिङ्गम् अस्ति तदेव लिङ्गं भवति. यदा क्रियाविशेषणं भवति तदा नपुंसकलिङ्गं द्वितीया विभक्तिः इति सामान्य नियमः. क्रियाविशेषणत्वेन यदा प्रयोगः क्रियते तदा नपुंसकलिङ्गे एव प्रयोगः भवति, द्वितीया विभक्तौ एव भवति. अतः अम् इत्येव पुत्रार्थं, भोजनार्थं, दानार्थं, क्रयणार्थम् इत्यादि समानं रूपं भवति. लिङ्गभेदः न भवति. एतत्तु केवलम् अत्र इति न, क्रियाविशेषणानां कर्मत्वं क्लीबता इत्येव नियमः. यत्र यत्र वयं क्रियाविशेषणानाम् उपयोगं कुर्मः तत्र सर्वत्रापि तथैव. शीघ्रं लिखति तत्र नपुंसकलिङ्गं द्वितीया विभक्तिः. अधिकं भाषते, मन्दं चलसि. किमर्थं मन्दं चलसि? परुषं मा वद. परुषम् इत्युक्ते कठोरं. Don't speak harshly. Why are you walking slowly? Adverb. क्रिया विशेषणम् इत्युक्ते सामान्यतः adverb इति यत् कथ्यते आङ्ग्लेन. क्रियायाः विशेषणं क्रियते. यदा सामान्यतः नामपदस्य विशेषणं तदा जानीमः. यल्लिङ्गं यद्वचनं या च विभक्तिः विशेष्यस्य, तल्लिङ्गं तद्वचनं सा च विभक्तिः विशेषणस्य. यदा क्रियायाः विशेषणं भवति क्रियायाः लिङ्गं नास्ति, अतः सामान्ये नपुंसकलिङ्गं भवति, द्वितीया विभक्तिः भवति इति नियमः. इदं तु क्रियाविशेषणानां सामान्य नियमः. अर्थशब्दः अपि, अर्थशब्दान्तः समासः अपि बहुधा क्रियाविशेषणत्वेन अस्माभिः उपयुज्यते. सामान्य नियमः. केचन अपवादाः सन्ति. यथा सुखेन जीवति, विलम्बेन आगच्छति, दुःखेन रोदिति इत्यादिषु क्वचित् तृतीया विभक्तौ अपि प्रयोगः अस्ति. सामान्य नियमः तु द्वितीया विभक्तौ इत्येव. बहु इति क्रियाविशेषणं वा क्रियाविशेषणत्वेन उपयोक्तुं शक्यते. सः बहु भाषते इत्युक्ते तत्र बहु इति क्रियाविशेषणम्. बहवः बालाः इत्युक्ते बालानां विशेषणं. बहु भाषते, बहु वदति इत्युक्ते क्रियाविशेषणमपि भवति. अव्ययं न. बहु इति अव्ययं न. तत् मया तु एतत् तदर्थमेव उक्तं. बहुषु अयं भ्रमः भवति, एतानि पदानि अव्ययानि इति. अव्ययं न. बहु इत्यपि अव्ययं न. बहुः, बहु, बहवः इति पुल्लिङ्गे, बह्वी, बह्व्यौ, बह्व्यः इति स्त्रीलिङ्गे, बहु, बहुनी, बहूनि इति नपुंसकलिङ्गे. सर्वत्र प्रयोगः अस्ति. किन्तु यदा क्रियाविशेषणं भवति तदा नपुंसकलिङ्गे द्वितीया विभक्तौ भवति इत्यतः बहु इत्येव रूपं. बहु, बहुनी, बहूनि, बहु, बहुनी, बहूनि. तत्तु अव्ययं न, क्रियाविशेषणम्. सो इदं तु एकः नियमः स्मर्तव्यः. अग्रे अनेन चतुर्थी तत्पुरुषः समाप्तः. सरलम्. एकं तु बली, हित, सुख, रक्षित एतैः समासः भवति. द्वितीयम् अर्थशब्देन सह समासः भवति. अग्रिमं पञ्चमी तत्पुरुषः. अयं सरलतरः.
इतोपि सरलः एकः एव नियमः पञ्चम्यन्तस्य भय भीति भीत भी एतैः शब्दैः सह समासः भवति तत्र भयं भीतिः भीः इति समानार्थकं फियर् इत्यर्थः भीत इति तु यः भीतिं प्राप्नोति सः भीतः भीतः भीता भीतं one who is afraid इत्यर्थः भयं भीतिः भीः इत्यस्य fear इत्येव अर्थः भीतशब्दस्य तु यस्याः व्यक्तेः भयम् अस्ति सा भीतशब्देन उच्यते भीतः भीता भीतम् इति चोरात् भयं चोरभयम् सिंहात् भीतिः सिंहभीतिः व्याघ्रात् भीतः व्याघ्रभीतः व्याघ्रभीता इत्यपि भवति व्याघ्रभीतम् इत्यपि भवति वृश्चिकात् भीः वृश्चिकभीः भीः इत्यस्यापि भयम् इत्येव अर्थः तत्र भयम् इति नपुंसकलिङ्गे भीतिः भीः इति द्वयमपि स्त्रीलिङ्गे भीतः इत्यस्य तु लिङ्गत्रयमपि भवति भीतः भीता भीतम् इति पञ्चम्यन्तस्य एतैः शब्दैः सह समासः भवति अत्र वाक्यानि दीयन्ते तत्र समस्तपदम् उपयुज्य वाक्यं वक्तव्यं वालिनः भीतः सुग्रीवः ऋष्यमूकपर्वते अवसत् Sugriva being afraid of Valin stayed in the Rishyamuka mountain. Valinaha bhitaha iti vigrahaha Aruna Magini. Valitaha bhitaha Pratipadikam kim? Vali. Valin. Ha. Valin bhita. Nakarantam pratipadikam asti chet? Takara. Nakarasya lopaha. Nakara lopa. Vali bhitaha. Vali bhitaha. Samyak. Vali bhitaha Sugrivaha Rishyamuka parvate avasat. Uttamam. Agrimam vakyam. Chorebhyaha bhayena vayam griham kilayitva swapimah. Chorebhyaha bhayam tena. Chora bhayaha tena. Purnam. Ekameva padam. Chora bhayaha tena. Tritiya vibhakta eva vadatu. Chora bhayena. Chora bhayena vayam griham kilayitva swapimaha. Uttamam. Mahalakshmi. Papat bhitihi. Papa bhitihi. Papa bhitihi manushyam punyakarmani pravartayet. So papa bhitihi, fear of papa, should encourage a man to do punya. So papa bhitihi manushyam punyakarmani pravartayet. Hanuman rakshasibhyaha bhitam Sitam Ashvasayamasa. Mohan Mohoday. Rakshasi Bhita. Rakshasi Bhitam. Hanuman Rakshasi Bhitam Sitam Ashvasayamasa. Samyak. Evam Bhita Bhiti Bhaya ityadi shabdaihi panchamyantasya samasaha bhavati. Sankshepaha adyatana chaturthi tatpurushasya niyamadvayam prathamam balihita sukha rakshita etaihi saha chaturthyantasya samasaha bhavati bhutebhyaha balihi bhutabalihi ityadi udaharanani punaha arthashabdena saha chaturthyantasya samasaha bhavati tatra visheshyasya lingam vachanam ashritya samastapadam bhavati balaya ayam balarthaha balaya iyam balartha
बालाय इदं बालार्थम्। सो अर्थशब्दान्तः चतुर्थी तत्पुरुषः विशेषणं भवति, क्रियाविशेषणम् अपि भवति। क्रियाविशेषणं यदा भवति तदा नपुंसकलिङ्गे द्वितीया विभक्तौ प्रयोगः क्रियते। बालार्थः, बालार्था, बालार्थम् इति। पंचमी तत्पुरुषे पंचम्यन्तस्य पदस्य भय, भीति, भीत, भी एतैः शब्दैः सह समासः भवति। चोरात् भयं, चोरभयम् इत्यादि उदाहरणानि भवन्ति। अत्र केचन प्रश्नाः सन्ति। अत्र चोरेभ्यः भीताः वयं गृहं कीलयित्वा स्वपिमः, तस्य अर्थः पृच्छ्यते। So we lock our doors. I mean, we sleep locking our doors due to fear of thieves. इत्यर्थः। चोरेभ्यः भीत्या गृहस्य कीलनं कृत्वा निद्रां कुर्मः इत्यर्थः। तत्र विग्रहवाक्यं लेखितुं चोरात् चोरभयेन, चोरात् भयं तेन इति विग्रहः। यदि साक्षात् विग्रहवाक्यं लिख्यते तदा चोरात् भयम् अथवा चोरेभ्यः भयं, चोरभयं तेन चोरभयेन इति। भीषास्माद् वातः पवते इति वेदवाक्यं, तत्र भीषास्माद् इति विग्रहवाक्यं। तत्र भीषास्माद् इति समस्तपदं न इति चिन्तयामि। डिस्क्लेमर, यदा वेदवाक्यानां विषये उच्यते तत्रत्य व्याख्यानं दृष्ट्वा एव वक्तव्यं। किन्तु भीषा अस्मात् इति पृथक् पृथक् पदं स्यात्। यतोः अग्रे भीषोदेति सूर्यः इत्यस्ति। भीषा उदेति सूर्यः। भीषा अस्मात्, अस्मात् भीषा वातः पवते। सो ड्यू टू फियर ऑफ हिम भगवान् वातः भवते। भीषा उदेति सूर्यः इत्यादि। भीषा इति पदं पृथक् पदं, तत्र तृतीया तत्र विभक्तिः अपि द्रष्टव्या, यतोहि वेदवाक्यमित्यतः तथैव वक्तुं न शक्यते। गुरुदक्षिणा इत्यत्र समासस्य विषये पृष्टं। गुरवे दक्षिणा इति न, तत्र चतुर्थी समासः न अङ्गीक्रियते, यतोहि सूत्रानुग्रहः नास्ति। सूत्रेण बलीहित सुख रक्षित इत्येतेषैः पदैः एव चतुर्थ्यन्तस्य समासः। अतः अन्यत्र गुरोः दक्षिणा गुरुदक्षिणा इति षष्ठी तत्पुरुषः एव, चतुर्थी तत्पुरुषः न भवति। वृक्षात् पतितानि पर्णानि, वृक्षपतितानि इति न भवति। तत्र सर्वत्र समासः न भवति। पंचमी तत्पुरुषः भय इत्यादि शब्दैः एव भवति। वृक्षात् पतितानि इत्येव सम्यक्। कदाचित् शिष्टप्रयोगः अस्ति चेत् सूत्रे योगविभागं कृत्वा साधयन्ति, किन्तु सामान्यतः अन्यत्र चतुर्थी तत्पुरुषः वा पंचमी तत्पुरुषः वा न भवति। अस्तु, अन्यः तत्र मया अनवधानात् परसवर्णः इति उक्तः। पूर्वसवर्णसन्धिः सुहृद् हितं, सुहृद्हितं हकारस्य पूर्वसवर्णेन वर्गचतुर्थः भवति। भिषग् हितम् इत्यत्र यद्यपि भिषज् इति प्रातिपदिकं भवति, तत्र जकारस्य कवर्गादेशः गकारादेशः भवति। गकारादेशः तत्र विशेषसूत्रमस्ति। अतः भिषज् हितम् इति स्थिते आदौ जकारस्य गकारः भवति। भिषग् हितम् अनन्तरं पूर्वसवर्णः भवति चेत् भिषग्हितम् इति रूपं भवति। तत्र चवर्गान्तं प्रातिपदिकं भवति चेत् तत्र कवर्ग आदेशः भवति। सामान्यतः भवति सर्वत्र। अन्ये प्रश्नाः सन्ति चेत् पृच्छन्तु। पति वृक्षात् पतितं सः पृष्टवान्। पतित इति अस्ति चेत् द्वितीय तत्पुरुषः आगच्छति खलु। तत्र पतित शब्दस्य योगे द्वितीया पंचमी इति विभक्तिद्वयं भवति। अर्थः भिन्नः।
यदा कूपं पतितः इति द्वितीया विभक्तिः उपयुज्यते सः अन्यत्र उपरि आसीत् तत्र कूपं प्रति पतितः इति कूपस्य कर्मत्वं तत्र द्वितीया तत्पुरुषः भवति यथा स्वर्गात् यदि भूमिं पतितः तर्हि भूमिपतितः नदीं पतितः नदीपतितः इत्यादि किन्तु वृक्षात् पतितः इत्यत्र सः उपरि आकाशात् वृक्षं प्रति पतितः इत्यर्थः न वृक्षात् तत्र अपादानत्वम् अस्ति वृक्षात् पतितः पतित शब्देन योगे so he falls from where to where, right? So patita, when he is falling there are two things. One is he is falling from somewhere, yathat swargat patitah आकाशात् पतितः आकाशात् पतितं तोयम् इत्यादि तत्र पंचमी विभक्तिः यतः अपादान संज्ञा भवति यत्र तु सः उद्दिश्य पतति सो व्हेन इट इज द ऑब्जेक्ट यू हैव द्वितीया विभक्तेः अर्थात कर्मणः तत्र द्वितीया तत्पुरुष समासः भवति अपादानस्य समास विधानं नास्ति अतः सामान्यतः समासः न भवति केषुचित् स्थलेषु प्रयोगमाश्रित्य समासः अस्ति बट इन जनरल पतित इत्यस्य अपादानेन सह समासः नास्ति कर्मणा सह समासः अस्ति धन्यवादः नमस्ते भगिनी नियमम् अनुसृत्य स्वीय समासपदं कल्पयितुं शक्नोति वा नियमम् अनुसृत्य शक्नोति आमां नियमम् आश्रित्य शक्यते किन्तु तत्र नियमाः ज्ञातव्याः के नियमाः इति नियमम् आश्रित्य निश्चयेन नूतन समासानां निर्माणं कर्तुं शक्यते धन्यवादः भगिनी गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो